ओम श्री गणेशाय नमः। अथ श्री गणपति स्तोत्रम्। नमो गणपतये तुभ्यं ज्येष्ठ ज्येष्ठाय ते नमः। स्मराणाधस्य ते विघ्नाः नातिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामैकः कार्य सिद्धिं चतुर्गमिष्यति। सा त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरण स्मरणात् तेऽपि ब्रह्माद्या यशस्विनः। परापरं ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्मा समीढिते। उक्तं हस्तिमुखं श्रुत्या त्वं ब्रह्मा परमेत्यपि। कृतं वाहनमाकुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न स्पर्शयतो मतिः। त्वां नाहेरम्ब कुत्रापि परतन्त्र त्वमीशिते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थना शृणु। त्वमेकदन्त विघ्नेश देवसेनर्भकोक्तिवत्। सत्कवीनां मध्ये एव नैकाण्यवंश कविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमाश्रितं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे। नानमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चन पद्धतिः। ज्ञाता वन्दान्यते स्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च तेनिशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वे तोनेन सदानंद प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठ ज्येष्ठाय ते नमः। स्मराणाधस्य ते विघ्नाः नातिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामैकः कार्य सिद्धिं चतुर्गमिष्यति। सा त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता। चरण स्मरणात् तेऽपि ब्रह्माद्या यशस्विनः। परापरं ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्मा समीढिते। उक्तं हस्तिमुखं श्रुत्या त्वं ब्रह्मा परमेत्यपि। कृतं वाहनमाकुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न स्पर्शयतो मतिः। त्वां नाहेरम्ब कुत्रापि परतन्त्र त्वमीशिते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थना शृणु। त्वमेकदन्त विघ्नेश देवसेनर्भकोक्तिवत्। सत्कवीनां मध्ये एव नैकाण्यवंश कविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमाश्रितं नौमि
सन्मतिप्रदकामदा ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे नानमस्य विधिं जाने त्वं प्रसीदाद्य केवलम् न मे श्रद्धा न मे भक्तिर्न त्वदर्चन पद्धतिः ज्ञाता वन्दान्यते स्मीति ब्रुवे साधनवर्जितः कर्तुम् स्तवं च तेनिशः प्रसीद कृपयोद्धरा प्रणामं कुर्वेतोनेन सदानन्द प्रसीद मे नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः स्मराणाधस्य ते विघ्नाः नातिष्ठन्ति कदाचन देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुता त्यक्त्वा त्वामैकः कार्य सिद्धिं जतुर्गमिष्यति सा त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता चरण स्मरणात् तेऽपि ब्रह्माद्या यशस्विनः परापरं ब्रह्मदाता सुराणां त्वं सुरो यतः सन्मतिं देहि मे ब्रह्मा पते ब्रह्मा समीडिते उक्तं हस्तिमुखं श्रुत्या त्वं ब्रह्मा परमेत्यपि कृतं वाहनमाकुस्ते कारणं त्वत्र वेदनो इयं महेश ते लीला न स्पर्शयतो मतिः त्वां नाहेरम्ब कुत्रापि परतन्त्र त्वमीशिते स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थना शृणु त्वमेकदन्त विघ्नेश देवशृणर्भकोक्तिवत् सत्कवीनां मध्ये एव नैकाण्यवंश कविं कुरु श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमाश्रितं नौमि सन्मतिप्रदकामदा ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे नानमस्य विधिं जाने त्वं प्रसीदाद्य केवलम् न मे श्रद्धा न मे भक्तिर्न त्वदर्चन पद्धतिः ज्ञाता वन्दान्यते स्मीति ब्रुवे साधनवर्जितः कर्तुम् स्तवं च तेनिशः प्रसीद कृपयोद्धरा प्रणामं कुर्वेतोनेन सदानन्द प्रसीद मे नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः स्मराणाधस्य ते विघ्नाः नातिष्ठन्ति कदाचन देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुता त्यक्त्वा त्वामैकः कार्य सिद्धिं जतुर्गमिष्यति सा त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता चरण स्मरणात् तेऽपि ब्रह्माद्या यशस्विनः परापरं ब्रह्मदाता सुराणां त्वं सुरो यतः सन्मतिं देहि मे ब्रह्मा पते ब्रह्मा समीडिते उक्तं हस्तिमुखं श्रुत्या त्वं ब्रह्मा परमेत्यपि कृतं वाहनमाकुस्ते कारणं त्वत्र वेदनो इयं महेश ते लीला न स्पर्शयतो मतिः त्वां नाहेरम्ब कुत्रापि परतन्त्र त्वमीशिते
स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थना शृणु त्वमेकदन्त विघ्नेश देवसेनर्भकोक्तिवत् सत्कवीनां मध्ये एव नैकाण्यवंश कविं कुरु श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमाश्रितं नौमि सन्मतिप्रदकामदा ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे नानमस्य विधिं जाने त्वं प्रसीदाद्य केवलम् न मे श्रद्धा न मे भक्तिर्न त्वदर्चन पद्धतिः ज्ञाता वन्दान्यते स्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवं च तेनिशः प्रसीद कृपयोद्धर प्रणामं कुर्वेतोनेन सदानंद प्रसीद मे नमो गणपतये तुभ्यं ज्येष्ठ ज्येष्ठाय ते नमः स्मराणाधस्य ते विघ्नाः नातिष्ठन्ति कदाचन देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः त्यक्त्वा त्वामैकः कार्य सिद्धिं जतुर्गमिष्यति सा त्वं गणपतिः प्रीतो भवब्रह्मादिपूजिता चरण स्मरणात् तेऽपि ब्रह्माद्या यशस्विनः परापरं ब्रह्मदाता सुराणां त्वं सुरो यतः सन्मतिं देहि मे ब्रह्मा पते ब्रह्मा समीडिते उक्तं हस्तिमुखं श्रुत्या त्वं ब्रह्मा परमेत्यपि कृतं वाहनमाकुस्ते कारणं त्वत्र वेदनो इयं महेश ते लीला न स्पर्शयतो मतिः त्वां नाहेरम्ब कुत्रापि परतन्त्र त्वमीशिते स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थना शृणु त्वमेकदन्त विघ्नेश देवसेनर्भकोक्तिवत् सत्कवीनां मध्ये एव नैकाण्यवंश कविं कुरु श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमाश्रितं नौमि सन्मतिप्रदकामदा ममापराधः क्षन्तव्यो नीतिभिः सम्प्रसीद मे नानमस्य विधिं जाने त्वं प्रसीदाद्य केवलम् न मे श्रद्धा न मे भक्तिर्न त्वदर्चन पद्धतिः ज्ञाता वन्दान्यते स्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवं च तेनिशः प्रसीद कृपयोद्धर प्रणामं कुर्वेतोनेन सदानंद प्रसीद मे।